ॐ श्रीगुरुभ्यो नमः। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। ॐ सोदितस्वातिरिक्तारिसूरिनन्दात्मभावितम् सूर्यनारायणाकारं नौमि चित्सूर्यवैभवम्। अस्य श्री आदित्यहृदयस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः, अनुष्टुप् छन्दः, आदित्यमण्डलान्तर्वर्ती परमात्मा देवता, सकलविघ्ननिवारण।